अष्टसप्ततितमः सर्गः श्रुत्वा तु भाषितं वाक्यं मम रामः शुभाक्षरं प्राञ्जलिप्रत्युवाचेदं सस्वर्गे रघुनन्दनशृणु ब्रह्मन् पुरावृत्तं ममैतत्सुखदुःखयोः अनतिक्रमाणीयं च यथापृ च सीमां द्विज पोरा राजा पिता मम महायशाः सुदेव इति विख्यातस्त्रिषु लोकेषु वीर्यवान् तस्य पुत्रद्वयं ब्रह्मन् द्वाभ्यां स्त्रीभ्यामजायत अहं श्वेत इति ख्यातो यवीयान् सुरथोऽभवत् तत पितरिस्वर्या ते पौरा तत्राहं कृतवान्राज्यं धर्म्यं च सुसमाहितः एवं वर्षसहस्राणि समतीतानि सुव्रत राज्यं कारयतो ब्रह्मन् प्रजाधर्मेण रक्षतः सोऽहं कालधर्मं हृदिन्यस्य ततो वनमुपागमम् सोऽहं वनमिदं दुर्गं मृगपक्षिविवर्जितम् तपश्चर्तुं प्रविष्टोऽस्मि समीपे सरसशुभे भ्रातरं सुरथं राज्ये अभिषिश्च महीपतिम् इदं सरःसमासाद्य तपस्तप्तं मया चिरं सोऽहं वर्षसहस्राणि तपस्त्रीणि महावने। तप्त्वा करं प्राप्तो मनुत्तमं तस्ये मे स्वर्गभूतस्य क्षत्पिपासे द्विजोत्तम बाधे ते परमोदार ततोऽहं व्यथीतिन्द्रियः गत्वा त्रिभुवनश्रेष्ठं पितामहमुवाचः भगवन्ब्रह्मलोकोऽयं क्षुत्पिपासाविवर्जितः कस्यायं कर्मणः पाकः क्षुत्पिपासानुगोह्यहम् आहारकश्च मे देव तन्मे ब्रूहि पितामह पितामहस्तु मामाह तवाहारसुधेव च स्वादूणि स्वाणि मांसाणि ताणि भक्षय नित्यशः स्वशरीरं त्वया पुष्टं कुर्वता तप उत्तमम् अनुप्तं रोगते श्वेतनः कदाचिन्मामते दत्तं न तेऽस्ति सूक्ष्मोऽपि तप एव निषेवसे तेन स्वर्गगतो वत्स बाध्यसेक्षुत्पिपासया स त्वं सुपुष्टमाहारैः स्वशरीरमनुत्तमम् भक्षयित्वामृतरसं तेन भृत्तिर्भविष्यति यदा तु तद्वनं श्वेत अगस्त्यः स महान् ऋषिः आगमिष्यति दुर्धर्षस्तथा कृच्छ्राद्विमोक्षयसे विमोक्ष्यसे विमोक्षयसे तारयितुं सौम्य शक्तः सुरगणनपि किं पुनस्त्वा महाबाहो क्षुत्पिपासावशं गतम् ोऽहम् भगवतः श्रुत्वा देवदेवस्य निश्चयम् आहारं गर्हितम् कुर्मि स्वशरीरं द्विजोत्तम बहून् वर्षगणान् ब्रह्मन् भुज्यमानमिदं मया क्षयं नाभ्येति ब्रह्मर्षे तृप्तिश्चापि ममोत्तमा तस्य मे कृच्छ्रभूतस्य क्रुछ्च्र कृच्छ्रादस्माद्विमोक्षय अन्येषां न गतिर्ह्यत्र कुम्भयोणिमृथे द्विजम् इदमाभरणं सौम्य तरणार्थं द्विजोत्तम प्रतिगृह्णीष्व भद्रं ते प्रसादं कर्तुमर्हसि इदं तावत् सुवर्णं च धनं वस्त्राणि च द्विज भक्ष्यं भोज्यं च ब्रह्मर्श दधात्याभरणानि च सर्वान् कामान् प्रयच्छामि भोगांश्च मुनिपुङ्गव तारणे भगवन्मह्यं प्रसादं कर्तुमर्हसे तस्याहं स्वर्गेणो वाक्यं श्रुत्वा दुःखसमन्वितं तारणायोपजग्राह तथाभरणमुत्तमम् मया प्रतिगृहीते तु तस्मिन्नाभरणे शुभे मानुषपूर्वको देहो राजर्षेर्विनशः प्रणष्टे तु शरीरेऽसौ परयामुदा मुदा तृप्तप्रमोदितो राजा जगामत्रिदेवं सुखं तेनेदं शक्रतुल्येन दिव्य दिव्यमाभरणं मम तस्मिन्निमित्ते काकुत्स्थदत्तमद्भुतदर्शनम् ఇతర్షే శ్రీమద్ రామాయణే వాల్మీకి ఆకావ్యే ఉత్తరకాండే అష్టసప్త సర్గ